मरत्विषु दाता दान्ता कान्तमना निदान्तं कान्तविद्यात् स्वदुःखकारणेनापि परं सुखोद्यता उहापोह विदध्यात्मव्याकुलो मोहवर्जिता अज्ञानुकंपि विज्ञाता अज्ञानो ज्ञातपरेङ्गिता निरङ्किता सांसवित्सर्व शिलक्षणानि शिष्यलक्षणानि सन्ति। अष्टविंशति श्लोका वर्तते। अष्टाविंशतितमः श्लोकः ऊहापोह विदध्यात्म अव्याकुलो मोहवर्जितः। ये भवति गुरुः आज्ञानुकंपी विज्ञात ज्ञानो ज्ञात परेङ्गितः। एतावता गुरुणामेव लक्षणानि प्रोक्तानि। निरंशः सांशवित् सर्वसंशयच्छिदसंशयः नयवित् विनयवितो विनीतन्नीतिरात्मवान्। निरंशः तत्र अंशभूतः तर्हि एव आगमशास्त्रे यः पूर्णाभिषिक्तः स एव गुरुः भवति। पूर्णाभिषेकस्य यः कर्ता तस्य पादुका सेव्यते। यतो हि सदु तस्मिन् अंशांशि भावः तस्य अपगच्छति। स परमेश्वरेण ऐक्यं प्राप्तः। निरंशः तत्र अंशांशि भाववर्ज्यः निरंशः। सांशवित् तत्र सांश अंशांशि तत्र अंगांगी भावं यः सम्यक् जानाति। सर्वसंशयच्छिद् संशयानां छेता असंशयः। स्वतः तस्य कस्मिंश्चित् अपि विषये संशयः न भवति। नयविद् विनयोपेतो विनीतनीतिरात्मवान्। नयं न्यायः न्यायशास्त्रं जानाति। विनयोपेतः विनयः अर्थात दान्तः विनीतः। यतो हि ये स्वतः शिष्यः यः पूर्वं शिष्यः आसीत् तस्यैव गुरुत्वं भवति। यः कस्यापि स्वयं कस्यापि शिष्यः नास्ति तस्य गुरुत्वं न सिद्ध्यति। अतएव स विनीतः गुरूणां पुरतः विनीतः। नयविद् विनयोपेतो विनीत नीतिरात्मवान्। व्याधिः प्रापित व्याधिः अप्रापित व्याधिः समाधि विधि संयुतः। व्याधिः अप्रापित व्याधिः एकस्तु कामक्रोधादि ये त्रिविध तापाः सन्ति। शरीरेभ्यः समाधिः संतुलित मानस शास्त्राभ्यासादिभिः यस्य अध्यवसायः निश्चितं तात्पर्यनिश्चयादिविधौ तात्पर्ये निष्ठितश्च यः वर्तते स भवति गुरुः। शौर्यवान् नायमात्मा बलहीनेन लभ्यः। कश्चित् दुर्बलः येन केनापि धर्षितः भीतः त्रस्तः आत्मज्ञः न भवितुं शक्नोति। अतएव गुरोर्लक्षणेषु श्रुतिशूरो अतिधीरश्च वीरो वाक्यविशारदः। तत्र वाक् अस्मदादीनां मते वाक्यविशारदः महावाक्यानाम् अर्थं सम्यक् जानाति तादृशः। वर्गोपेत समारंभो गभीरो दंभवर्जितः आदर्श इव विद्यानां न तु दर्शन दूषकः। त्रिविद्याक्रमे दर्शनेतरा निंदया एवं भवति महात्रयपुर सिद्धांत। किं भवति? दर्शनेतरा निंदया इतरेषां दर्शनानां निंदा अत्र न भवति। यतो हि तत्तत् अधिकारी और अर्थित्व और अधिकार अर्थित्व भेदेन सर्वेषां दर्शनेषु यस्मिन् कस्मिंश्चित् अपि दर्शने अधिकारः वर्तते। विक्षिप्त चित्तस्य योगे ऊहापोह तर्कादि निपुणस्य सांख्ये न्याये वा अधिकारः वर्तते। ये समाहित चित्तस्य भवति ये कर्म यः कर्मसु आसक्तः कर्मफलं स्वर्गादिकम् इच्छति तस्य पूर्वमीमांसायां यः ऐहिकामुष्मिकेभ्यः निर्विण्णः तस्य उत्तरमीमांसायाम् अधिकारः। एवं अर्थित्व तारतम्येन तत्तद्दर्शनेषु अधिकारिता चार्वाकस्यापि तत्र प्रोक्तं येन केन विधिना बहु अन्नं कुर्यात्। अन्नकोशस्य विवेके अन्नादीनां सम्पादनस्य अपि देहाभिमानस्य देहे अपि आत्माभिमानित्वं भवति परंपरया सहकारी। नो चेत् यदि देहाभिमानं पूर्वमेव परित्यक्तम् उपजीव्यादिलाभे तु जीवन मुक्ति सुखम कुतः।
देहस्य स्थित्यर्थं यत्किमपि उपजीव्यं भवति तेषाम् अलाभे जीवन्मुक्तिसुखः न सुखं न भवति। प्रत्युत देहाभिमान दार्ढ्येन देहे ममत्वादिदार्ढ्येन क्षुत्पिपासा शीतोष्णसुदुःखादिजन्येन देहाभिमानेन भूयवेव अनात्माग्रहः भविष्यति। अत एव वाक्यविशारदः वाक्यविशारदः वर्गापेतसमारम्भो गभीरो दम्भवर्जितः वर्गोपेतसमारम्भः। तत्र कामक्रोधादिभिः धर्मादिचतुर्वर्गेषु अपेतः अर्थात चतुर्षु पुरुषार्थेषु यस्य गतिः स्यात्। ये एकान्ततः मुमुक्षवः उदासीनाः तेषाम् आचार्यत्वं न भवति। ग्रन्थान्तरे में अधीतं किंचित लोकान् उद्दिधीर्षया येषां किंचित लोकसंग्रहे प्रवृत्तिः भवति ते भवन्ति आचार्याः। तो अत्र धर्मादि चतुर्वर्गस्य पालने उत्साहवान् धर्मार्थ काम मोक्षेषु विनियोगः। यदि स्वयं न इच्छति, स्वयं यदि विरक्तः गुरुः धर्मार्थ काम अर्थात पुरुषार्थाभाषेषु यस्य प्रवृत्तिर्मापि स्यात् न स्यात् और आत्यन्तिके पुरुषार्थे यस्य प्रवृत्तिर्भवति तस्यापि आचार्यत्वं भवति। किंतु शिष्यादिभ्यः ये शिष्यस्य धर्मार्थ कामादिषु येषां वासनावशिष्टा कर्मेण वा यस्य फलभोगः अवशिष्टः तान् शिष्यान् प्रति प्रापयितुम् अपि गुरुणा धर्मार्थ कामादि विषये अप्रवत्तः स्थेयम्। अर्थात एकान्ततः ये मुमुक्षवः उत्तमाधिकारिणः निर्वाण दीक्षायाम् अधिकृताः तेषामपि गुरुत्वम् अर्थात लोकानाम् उद्धारकत्वं न भवति। कथम रामसलाही महाभागा रामसलाही जी संप्राप्ता किम न सन्ति वा किञ्चित् लागिन् कृतं मेभ्यः प्रिन्सिपलान् नारायण नारायण अत्र येषां नाम तु दृश्यते किन्तु स्वतः न सन्ति। तस्य पादारविन्दोत्थरजपटलभूषणः स्नानमप्राप्य न प्राप्यं प्रायो बुद्धिमतीप्सितम्। एतत्र लिखितं भागवते विवर्तते विना महत्पादरजोऽभिषेकम् रघुगणैतत्तपसा न याति विना महत्पादरजोऽभिषेकम्। एकादशमी स्कन्धे वर्तते स्मर्यते बहुवी भागवतं न पठ्यते ये नीरज जी पठति वा जी समझे। तत्र वर्तते अकोविदकोविदवादवादान् वदस्यतो नातिविदां वरिष्ठः जी जी रघुगण उपदेश रघुगणोपदेशे जड़भरतः रघुगणं प्रति उपदिश्यते। जी जस्ट रघुगणैतत्तपसा न याति विना महत्पादरजोऽभिषेकम्। ये तपसा केवलं पौरुषेण यत्नेनैव तत् आत्मनः नित्यशुद्धमुक्तस्वभावः अधिगन्तुं न शक्नोति कश्चित्। अस्य कृते विना महत्पाद गुरुवसदनं विना तत्त्वज्ञानां शरणागतिं विना तेषाम् अनुग्रहं विना एवं न आयाति। यः विप्रोक्तं तस्य पादारविन्दोत्थ शिष्यस्तदा वर्जनकृत देहेन द्रविणेन च। शिष्यः भवति आवर्जनकृत शिष्यः यः त्रिकरण्या गुरूणां शुश्रूषायां निरतः स भवति शिष्यः। शरीरेण मनसा द्रव्यादिभिः यः गुरोः शुश्रूषां करोति शिष्यस्तु कः यस्तु गुरुभक्त एव। गुरुस्तु गो यस्य हितोपदेष्टा शिष्यस्तु गो यस्तु गुरुभक्त एव। तस्य पादारविन्दोत्थरजः पटलभूषणः स्नानमप्राप्य न प्राप्यं प्रायो बुद्धिमतीप्सितम्। द्रविणेन तदा वरजनकृत शिष्यः अर्थात गुरुम् अन्विष्य सम्यक् गुरुम् अन्विष्य यतो हि गुरवः गुप्ता भी भवन्ति। कोऽपि गुरुः अहं गुरुः एवं जानामि एवं न जानामि इति स्वात्मानं न ज्ञापयति। ते सर्वे वञ्चकाः भवन्ति। लुण्ढकाः सन्ति। लुण्ढकाः गुरुशिष्यपरम्परया चैत्राः
मैत्रः देवदत्ताय कथयति बहुवो देवदत्तः अमुकः चैत्रः सः ब्रह्मज्ञानी वर्तते तेन बहुज्ञातम् अस्य आशिषाः फलन्ति अस्यैव चेला भूयताम्। तो एवम् अन्योन्यं पाशयन्ति छलेन बलेन ते शिष्यान् पाशयन्ति तादृशा गुरवः न भवन्ति। शिष्येण गुरोः आवर्जनं कृत्वा अन्विष्य गुरुम् अन्विष्य तदनन्तरं द्रविणेन देहेन मनसा पादारविन्दस्य गुरोः शुश्रूषां विधाय तस्य पादारविन्दोत्थरजः पटलभूषणः स्नानम् अप्राप्य रजः पटपादोत्थरजः विना महत्पादरजोऽभिषेकं चरणधूलिपांशुभिः यः न मूर्धाभिषिक्तः यः मूर्धाभिषिक्तः न वर्धते तस्य ब्रह्मज्ञानम् आत्मज्ञानं वा न फलति न स्फुरति। तो तादृशः गुरुः तस्य चरणारविन्दरजेन स्नातः अलङ्कृतः बुद्धिमान् एव परमं बुद्धिमान् एव आत्मानं प्रत्यभिजानाति और यन्नैवं तन्नैवम् नित्यशः कायवाक् चित्तैस्त्रिद्वैकाधिकावधिः परिचर्या परशिष्य स्यात् सुसंयत मानस शिष्यः कायवाक् चित्तैः त्रिः द्विः एकाद ब्राह्मणः सन् एकवर्षपर्यन्तं क्षत्रियः वर्षद्वयं वैश्यः वर्षत्रयम् और अत्र चतुर्णां चतुर्थश्चतुर्लेखः नास्ति परिचर्या परः शिष्यः स्यात् सुसंयत मानसः युक्तलक्षणसम्पन्नस्य गुरोः एक द्वि त्रि वर्षपर्यन्तं सेवां कुर्यात् इति गुरोः लक्षणं शिष्येन गुरोः कथं परिचयः इति एतावता प्रोक्तम्। इदानीं शिष्यलक्षणं पठ्यते। जी स्वामीजन तं तथा विदमालक्ष्य तथा विप्लववादिनं मातृता पितृतः शुद्धं बुद्धिमन्तमलोलुपम् अप्तेयवृत्तिमास्तिक्य युक्तं मुक्तीकृतोद्यमम् अकलङ्कं मृषाहीनम् अहीनदिव्यमानसं ब्रह्मचर्यततं परिचर्यापरं गुरो अल्पाहार निद्रं पूज्य अच्छा, शिष्य संस्कारः शिष्य स्वीकारः कथं भविष्यति तथाविधम् आलक्ष्य गुरुं तथा अवितथवादिनम् अवितथः भवति मृषावादः गुरुः न स्यात्। गुरुः यतो हि गुरुः यमशमः तत्र यमनियमेषु निरतः अतएव तत्र सत्यहिंसा ब्रह्मचर्य आस्ते अवैग्रहादि व्रतेषु गुरुः सदैव निरतः भवति। अतएव अवितथवादिनं गुरुं यद्वा अवितथवादिनं शिष्यम् अस्य अवितथवादिना इति वादी इति शिष्येण अपि शिष्येपि सुसङ्गतः तथा अवितथवादिनं मातृतः पितृतः शुद्धं बुद्धिमन्तम् अलोलुपम्। मातृतः शुद्धः तत्र प्रोक्तम् आचार्यवान् मात्रमान् पितृवान् आचार्यवान् पुरुषो वेद। मातृतः मातृपरंपरातः पितृपरंपरातः यह शुद्धः और यह आचार्य परंपरा मातृतः पितृतः शुद्धम बुद्धिमंतम अलोलुपम। बुद्धिमान अर्थात शास्त्रादि ग्रहण धारण इत्यादिषु समर्थः अलोलुपम लुप्तः धनादि लोलुपः शिष्यान् न स्यात्। ईदृशं गुरुः शिष्यम् ईदृशं गुरुं कृतार्थी स्वीकुर्यात्। अस्तेयवृत्तिमास्तिक्य युक्तं मुक्तिकतोद्यमम् अकलंकं मृषाहीनम् अहीनद्रव्यमानसम्। अस्तेयवृत्तिम् अस्तेयवृत्ति द्विप्रकारः भवति स्वस्य परस्य वा अयि तत्र लिखितं सर्वत्र निर्विण्णस्येव मोक्षे अधिकारः। ईशावास्य न अस्य टीकायां पुरुषसूक्तस्य टीकायां सायणाचार्यः लिखति उद्भटाचार्यः सर्वत्र निर्विण्णस्य एव योगे अधिकारः। तो तत्र ऐहिकेभ्यः निर्विण्णः भवति शिष्यः। स्वस्य मा गृधुः कस्य सिद्धनं स्वस्य परस्य वा धनं मा गृधुः मा अभिकाङ्क्षीत। एवं अस्तेयवृत्तिः अस्तेयवृत्तिम् आस्तिक्य संयुतम्। आस्तिक्यम् अत्र अस्ति जगत्कर्ता ईश्वरः इति आस्तिक्यम् अस्ति कर्मफलम् इति विश्वासः आस्तिक्यम् मुक्तिकृतोद्यमम् एकान्ततः मोक्षो स्यात्। नित्यानित्यवस्तुविवेकः इहामुत्र फलभोगवैराग्यम्
शमदमौपरति तितिक्षा श्रद्धा समाधानम् एतेषाम् आभासमात्रं भवति। कथं यदि मुमुक्षा न स्यात् सति मुमुक्षायाः एतेषामेव तत्र सार्थकत्वं भवति, फलितार्थत्वं भवति। अत एव शमदमादीनां विवेकवैराग्यादीनाम् अपि वैफल्यं मोक्षायाः विना एतेषां वैफल्यं भवति। अत एव शिष्यलक्षणं प्रोक्तं मुक्तिकृतोद्यमः मोक्षाय बद्धपरिकरः। अकलङ्कं ये बहु लोकेषु विगर्हिताः भवन्ति तेषामपि शिष्यत्वं न भवति। ये कामक्रोधादिविधौ लोके गर्हिताः तेषां गुरुत्वं न भवति, शिष्यत्वं न भवति। अकलङ्कं मृषाहीनं, तन्मृषाहीनं ये मृषा नाम असत्यवादे निरताः शिष्याः न भवति। ब्रह्मचर्यनितं हीनम् अद्रव्यमानसम्, अद्रव्यमानसं ये गुरोः द्रव्यं गुरोः झटिति म्रियेत तस्य दक्षिणा द्रव्यादिसञ्चयः मदीय एव तावत् स्यात् इति मन्वानाः अपि शिष्याः न भवन्ति। ते तादृशाः शिष्याः न स्वीकार्य। ब्रह्मचर्यरतं नित्यं परिचर्या परं गुरोः, ब्रह्मचर्यं मत्स्यसि प्रकारं भवति। एकस्तु अष्टाङ्गमैथुनपरित्यागः भवति, अर्थात् स्मरणं कीर्तनं केली स्पर्शनं गुह्यभाषणं संकल्पाध्यवसाय च क्रियानिष्पत्तिरेव च एतेषां परित्यागः भवति ब्रह्मचर्यं। द्वितीयं भवति ब्रह्मचर्यम् अग्निहोत्रम् आपोषणम् और समिद्धांस्य आहार समिदादि आहरणं, गुरोः अग्निपरिचर्या, गुरोः वेदाभ्यास। ब्रह्मचर्यं भवति ब्रह्मणि वेदे चरतुं शीलम् अस्य इति ब्रह्मचर्यम्। तो वेदाध्यायिनः वेदाध्यायीषु एव ब्रह्मचर्यत्वं रूढी वर्तते। कथं द्विवेदीजी? द्विवेदी सन्ति चित्रकूटे एव स्थितः। परिचर्या परं गुरोः अल्पाशनिद्रं, शिष्यः गुरोः परिचर्यायां शिष्यः सदैव अप्रमत्तः स्यात्। द्विजस्याचार्यसेवनं, तत्र रामचन्द्रभागवते लिखितं तब ईक्षावनौकसां भिक्षोर्धर्मः शमो हिंसा तब ईक्षावनौकसां गृहस्थस्य भूतरक्ष्ये ज्या द्विजस्याचार्यसेवनं। द्विजः अत्र ब्रह्मचारिणां बटूनाम् एक एव धर्मः स तु भवति आचार्याणां सेवनौ परिचर्या। अल्पाशनिद्रं पूजायाम् अनल्पकृतकल्पनं कल्पनम् अधीतवेदं स्वाधीनम् अनाधिं व्याधिवर्जितम्। अल्पाशनिद्रम्, अल्पाहारी, स्वल्पशायी, स्वल्पशयनादिषु प्रमत्तः अप्रमत्तः। पूजायाम् अनल्पकृतकल्पनम्, पूजा इत्यादिषु अनल्पकृतकल्पनम् अर्थात् पूजा देव द्विज गुरु प्राज्ञ पूजनं शौचमार्जनं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते इत्यादि युक्त्या एतेषु देव द्विज गुरु प्राज्ञ पूजन शौच आर्जव इत्यादिषु निरतः भवति शिष्यः। अधीतवेदं स्वाधीनम् अनाधिं व्याधिवर्ज्य। अत्र द्वितीयान्तम् ईदृशं शिष्यं गुरुः स्वीकुर्यात्, परिगृह्णीयात्, ईदृशं शिष्यं स्वीकुर्यात्। तर्हि अत्र द्वितीयम् अधीतवेदं, स्ववेदशाखायाः येन अध्ययनं कृतं। यद्वा स्वाध्याय इति प्रणवादीनां गायत्र्यादीनां पवित्राणां मन्त्राणां जपादिषु निरतः। तो अस्मदादीनां पक्षे यतोहि प्रपञ्चसारतन्त्रम् अत्र विद्यायाः अत्र निरूपणं वर्तते। तो अतएव अधीतवेद इत्यनेन अधीत उपनिषत् भागः। अधीतवेदः वेद श्रुति इति पदस्य उपनिषत्सु एव उपचारः इति भामतीकारः। तो अधीतवेदः यद्वा
अधीत निश्चित वेदस्य तात्पर्यः श्रुतिषडलिङ्गद्वारा वेदस्य अभेदज्ञाने परमं तात्पर्यं वर्तते इति दृढं निश्चयं यस्य स एव अधीतवेदः स एव श्रोत्रियः। स्वाधीनमनाधिं व्याधिवर्जितं स्वाधीनः स्यात् ये कस्यचित् कस्यचित् पारतन्त्र्येण केनचित् प्रेरितेण भीषितः त्रासितः शिष्यः यः शिष्यः भवति तादृशः न उद्ध्रियते तादृशः न स्वीक्रियते स्वाधीनः अनाधिं व्याधिवर्जितः तत्र लौकिक आधिव्याधि इत्यादिभ्यः विनिर्मुक्तः तरुणं करुणावासं तो तरुणम् अर्थात् शिष्यत्वं एतेषामेव भवति यः बाल्यादेव अकृतोद्वाह अध्ययनानन्तरं यः भवति गुरोः गुरुकुलादिषु गुरुकुले यः निवसति गुरुकुले निवसन् अत्यन्तं खेदयन् आत्मानम् एवं विधः शिष्यः भवति तो अत्र अधीतः तरुणं करुणावासम् अधीतं करुणावासं करुणः कारुण्यं यस्य महद्दैन्यं कारुण्य इत्यादि अत्यन्तं खेदयन् आत्मानम् एवं भवति करुणावासः। करुणावासः और गुरोः शुश्रूषया येन गुरवः परितोषिताः तादृशः शिष्यः स्वीकार्यः। सुवेशमेषणातीतं अमलं विमलाशयं सुवेशं सुवसनम् अर्थात शुद्धं धौतं धौते वाससी धारयति मलिनं मलिनांबरं न धारयति कायिन कच्छशुद्धिः वाक्शुद्धिः मनःशुद्धिः इत्यादि विधौ यः सदैव शुद्धः और सुवेशः अत्र पिठवेशः न भवति शिष्यः यदि विरक्तः अकृतोद्वाह तर्हि एककच्छं वेष्टिगाधयति किं भवति कटिवेष्टनं कटिवस्त्रं धारयेत् यदि कृतोद्वाह तर्हि पञ्चकच्छं त्रिकच्छं वा स्वसम्प्रदायानुसारेण धारयेत्। तो विटवेशधारी विटाः यथा गुण्डाजनाः नानाप्रकारं वेषान् विचित्रवासांसि धारयन्ति तद्वत् यः धारयति स शिष्यः न भवति। सुवेशमेषणातीतम् एषणा अतीतः अत्र एषणायाः अतीतः द्विप्रकार एकः तु सन्न्यासदीक्षायाः समये व्रियत् एषणानाम् एषणात्रयाः प्रणिधानं भवति लोकेषणा पुत्रेषणा वित्तेषणा एतेषां प्रणिधानं भवति लोकेषणाय वित्तेषणाय पुत्रेषणाय वित्तितोऽहम् इति यतिभ्यः तदानीं सङ्कल्प्यते। एषणात्रयः भवति द्वितीयः भवति मानसिकसन्न्यासी ये एकान्ततः मोक्षवः सन्ति ते ऐहिकं किमपि न इच्छन्ति पुत्र वित्त दारः और यश इत्यादिभ्यः ये अतीताः ते भवन्ति एषणातीताः। अमलं विमलाशयं स्वतः तत्र कायिकं वाचिकं मानसिकं सर्वविधं मलं प्रमृज्य तपसा शक्तिपातादिविधौ गुरोः शुश्रूषया निर्मलाः भवन्ति। अमलं व्याधिवर्जितं तत्र व्याधीनां व्याधिस्तेन निद्रालस्य प्रमाद अविरतिभ्रान्तदर्शनादीनां योगे प्रत्यवायत्वात् एभ्यः पूर्वम् एव विनिर्मुक्तः स्यात्। यद् गुरुभ्यः भवव्याधिः चिकित्स्यते यदि उदरशूलः शिरशूलः तत्र ज्वरादिव्याधयः गुरुणा न चिकित्स्यन्ते अतः एव स्वयं शिष्यः निरोगः। विमलाशयं सुप्रसन्नसन्नाङ्गं सुप्रसन्नमसन्नाङ्गं सदा सन्निहितं गुरु सदैव गुरूणां पुरतः एव यदानीं गुरवः गुरूणां पुरतः स्थित्वा गुरूणां परिचर्यादिकं कुर्वाणः गुरूणां सन्निधौ एव तिष्ठेत्। परोपकारनिरतं विरतं परदूषणे परोपकारे
यत्किमपि येन जनाः उपक्रियन्ते तत्र सदैव उद्यतः स्यात् परदूषणे निरतं। दूषणं परदूषणानाम् उद्घाटने यद्वा दूषणे पर अन्येषां तप इत्यादिषु दूषणं न कुर्यात्। मातृवत् पर गुरुपत्नीषु गुरुपत्न्यः मातावत् भ्रातृवत् तत्सुतानि गुरुपुत्राः भ्रातृवत् भाव्यन्ते शिष्येण। स्मरन्तम् अस्मरावाधम् स्मरन्तम् अस्मरावाधम् स्मरन्तम् अर्थात मातृवत् स्मरन्तं सदैव स्मृति प्रत्ययः शिष्यस्य सदैव स्मृतिवृत्तिः तेन आसाद्यते। यदि केचन भवन्ति गुरुणा शिक्ष्यमाणाः आदौ नैव अवबुध्यते गुरुः किमुच्यते तत्र गुरुणा यद् कथञ्चित् गुरुणा यदुक्तं तद् अधिगच्छन्त्यपि तदनन्तरम् एक-द्वि-घटिकाया अनन्तरं सर्वं विस्मर्यते। तु तत्र अवहितः स्यात् सन्निहितं गुरु परोपकारनिरतं स्मरन्तम् अस्मरावाधम् अस्मरावाधं स्मृतो अस्मरः अर्थात विस्मृतिः तं बाधते। तत्र विशुद्धसत्त्वस्य आसादनेन अपस्मारः अल्पस्मारः अन्यथा स्मरणं न भवति। एषण परदूषणे निरतः मातृवत् जातुं स्मितोपेतं सदैव स्मितपूर्वाभिभाषेण। यदा भगवान् श्रीरामः स्मितपूर्वाभिभाषितः सदैव स्मेरवक्त्रः भवति। यत्कमपि न अवागुरुते येन केनापि कलहादिकं मनेन न क्रियते अविस्मितम् एव एवं विधं गुणं परीक्ष्य स गुरुः शिष्यं परिगृह्येत। अत्र शिष्येन शिष्यः एवं गुणसम्पन्नः शिष्यः कार्यः, नो चेत् तस्य गुरोरेव इतरः दुःखकृत् गुरोः। ईदृशः शिष्यः गुरूणां महत् आह्लादाय भवति और यह विपरीत गुणोपेतः स गुरुं एव इतरः दुःखकृत् गुरु। तो एतावता सद्गुरु शिष्यलक्षणानि प्रोक्तम्। इदानीं शिष्याणां कीदृशाः शिष्याः गुरुभिः परित्याज्य तेषां वर्णनं भवति। अलसं क्लिन्नं क्लिष्टं कष्टान्ववायजं दम्भान्वितगम्भीरं चण्डं पण्डितमानिनम्। अलसं यत्र स्नानशौचादिषु यः अप्रमत्तः, मलसंक्लिन्नं यः अलसः स मलसंक्लिन्नं भवति। स्वभूते स्नानसन्ध्यादिषु अप्रमत्तः नैव करिष्यति, अतएव शरीरेऽपि मलम् उपचीयते तस्य और मनसि अपि मलं भवति। क्लिष्टं कष्टान्ववायजं यः अन्वयः तस्य बहुकुलीनं नास्ति। यद् कठिनस्वभावः कठोरस्वभाववान् दम्भान् विदम अगम्भीरं चण्डं पण्डितमानिनं। स दम्भी अर्थात दम्भो अहंकारः, अगम्भीरं तरल चित्तवृत्तागः, चण्डं क्रुद्धः रौद्र वेषं, पण्डितमानिनं। यद् पण्डितमानिनम् अर्थात न अविज्ञाय अपि यः तत्र अविनिविष्टः, येन ज्ञातं तस्य अत्र प्रसंगः नास्ति। यः वस्तुतः पंडितः तस्य त पाण्डित्याभिमानं न भवति। तेन ज्ञायते कि यदध्येयं तस्य तु परं पारं क्वचिदस्याः परमं जगाम। यदस्माभिः अधीतं तत्तु किमपि नास्ति। एवं तस्य दम्भः अहंकारः पाण्डित्याभिमानित्वं न भवति। पंडिताभिमानित्वं भवति यः स्वल्पं जानाति। रागिणं रोगिणं भोगलालसं बालसंमितं। रागिणं यः स्त्री पुत्र दारादिषु अतीव अनुरक्तः, रागिणं तस्यपि शिष्यत्वं न भवति। रोगिणं रोगग्रस्तस्य शिष्यत्वं न भवति। गुरुणा सकाशात् यत् गुरुणा उपदिश्यते तन्नैव पालयिष्यति। वैद्यादिभिः यत् उपदिश्यते तत्रैव स आरोग्यकामः
वैद्यादीनाम् एव उपदेशान् तावत् सद्गरिष्यति, गुरूणाम् उपदेशान् नये। रौद्रं दरिद्रं निद्रालुम् आद्यूनं क्षुद्रचेष्टितम्। रौद्रं सदैव कलहाय अन्येषां धर्षणाय यः सदैव उद्यतः। रौद्रं दरिद्रं, दरिद्रः तेषामपि न भवति। अदत्तदानाच्च भवेत् दरिद्रः, दारिद्र्यभावाच्च करोति पापम्। यः दरिद्रः तत्र एवम् अन्वीयते तेन दानादिकं न कृतं, सुकृतं न आचरितम्, अत एव स दरिद्रः। तो दरिद्रः अत्र दारिद्र्यम् अपरिग्रह इत्यनयोर्भेदः वर्तते। अस्माकं भाष्यकारैः सुवर्णज्योतिः एवम् अस्य भाष्यावसरे भगवतः य आदित्यामण्डले पुरुषः प्रत आपरणकाग्रात् सुवर्णः हिरण्मयः, तो हिरण्यज्योतिः हिरण्यमय सुवर्ण सदृशी ज्योति तत्र उच्यते। हिरण्य दरिद्राणां यदीनां गृहे सुवर्णं तु नैव भवति, तो तेषां ज्योतिः केवलं ज्योतिमात्रस्य ध्यानं क्रियते, वस्तुतः सुवर्णस्य न। अत्र दारिद्र्यम् अपरिग्रहः न भवति। दारिद्र्यं सन्तोषस्य तत्र अपरिग्रह वैराग्यं भवति विशुद्धसत्त्व सतोगुणस्य कार्यम्, और दारिद्र्यं भवति अकर्मण्यानां तमोगुणस्य कार्यम्। निजंसमन्दं बधिरं पंगुं व्यङ्गममङ्गलं क्षुद्रचेष्टितं यक्षुद्रकर्मसु यः निरतः तादृशः विशिष्य न कार्यः। अतिदीर्घम् अतिह्रस्वम् अतिस्थूलं कृशात्मकम् अतिदीर्घं अतीव प्रांशो ये भवन्ति ते शिष्याः न भवन्ति। अतिदीर्घम् अतिह्रस्वम् ये वामनाः खरवाः अतिखरवाः अपि शिष्याः न भवन्ति। अतिस्थूलम् अतीव पीवराः तेपि शिष्याः न भवन्ति। अतीव क्षुत्परीतापि शिष्याः न भवन्ति। परदाररतं भीरुं परद्रव्येषु परियोषितादिषु यः आसक्तः, भीरुः अर्थात भीतः त्रस्तः, दारुणः अर्थात जघन्यवृत्तिवान्, सतां वैरी यः सतां महतां महत्सु बद्धवैरः, तुच्छं हेयं लब्धवैराग्यं तु अलब्धवैराग्यम्। तुच्छं तु अलब्धवैराग्यं, तुच्छं भवति भूलोकमारभ्य ब्रह्मलोकपर्यन्तानां पर्यन्तेषु सुखेषु काकविष्ठावत् अत्यंत तुच्छ बुद्धिमान् तद्भवति तुच्छत्वम्। तो यस्य नास्ति स स्वतः तुच्छ। अलब्धवैराग्यम् अर्थात आवेक्षा गर्भवासादि कर्मजा गतयः नृणां मनुः लिखति। पुराणश्रवणादिभिः स्मृतीनां परिशीलनेन यः नित्यानित्यवस्तु विवेकवान् भवति स एव भवति लब्धवैराग्यः। यः एवं वैराग्यम् इति यस्य न उत्पन्नं स भवति अलब्धवैराग्यस्तब्धम्। स्तब्धः भवति अवष्टब्धः बुद्धिः, स्तम्भितबुद्धिः। एकस्तु स्तब्धः भवति अभिमानी, अपरः भवति लुप्तकबान्धवम्। यस्य बान्धवादीनां क्वचित् नास्ति, क्व निवसन्ति, कीदृशाः सन्ति, असौ कीदृशेषु उत्पन्नः यद् ज्ञातुं दुःशक्यं तव स भवति लुप्तबान्धवः। आदित्सुं कुत्सितं वत्सं विभत्सं मत्सरान्तकम्। आदित्सुं सदैव ये दक्षिणा धन दान इत्यादि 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 इत्यादिम् आदातुम् एव यस्य सदैव प्रवृत्तिर्भवति स भवति आदित्सु नित्ययाचकः। कुत्सितं वत्सम्, आदिकुत्सितः गर्हितः सर्वलोकगर्हितः वत्सः, वत्सः भवति ये बालकादिवत् यः तरलकरणः तरलन्तःकरणः दुर्मदम् अतीव अभिमानी मूर्खमानसम्। ये मूर्खाः भवन्ति, ये कार्याकार्यविधौ प्रमत्ताः, ये शास्त्राध्ययनवर्ज्याः और ये महतां पुरतः ये दुर्विनीताः ते मूर्खमानसाः। प्रत्यग्रमुग्रं व्यग्रेह अग्रगण्यं दुरात्मनाम्। प्रत्यग्रम उग्रम प्रतिवातम एक वार्ताम तस्मै यदि एक वार्तां कश्चित् ब्रूयात् स दशवार्तां
प्रतिब्रूते प्रत्यग्रम उग्रम व्यग्र इहम अग्रगण्यम व्यग्रेहम व्यग्रः स्वतः व्यग्रः अन्यान् उद्वेजयति तादृशः व्यग्रेह व्यग्रेह भवति बालिश्यम् अस्य मूर्खमानसं बालिश्यम् अग्रगण्यं दुरात्मनाम् अग्रगण्यः भवति किन्तु दुरात्मनाम् अग्रगण्यः ये तत्र वाल्मीकिरामायणे अस्मिन् रामचरितमानसे अपि वर्तते बन्धौ प्रथम असज्जनचरण तत्र येषां केषाञ्चित् अपि उल्लेखः वर्तते ते सर्वे तादृशाः शिष्याः न कार्याः अन्यथा इतरः दुःखकृद्गुरोः तेन गुरवः एव प्रत्युत व्यसनं प्राप्नुवन्ति ईदृशं शिष्यं परिगृह्य भ्रष्टव्रतं व्रतात् सावित्रादिव्रतात् भ्रष्टः तमस्पृष्टं तमसा अज्ञानेन स्पृष्टः क्लिष्टम् इष्टापहं नृणां जनानां क्लिष्टं क्लेशं प्रापयति और इष्टम अपहरति स्वार्थकृत्ये प्रसक्त्या केवलम् आत्मनः स्वार्थार्थम् एव तस्य चेष्टा भवति निरर्थारम्भणं शठम् आरम्भाः निरर्थकाः भवन्ति यस्य कश्चित् पारमार्थिकः ऐहिकः आमुष्मिकः वा यस्य कश्चित् लाभः नास्ति निरर्थः तादृशः तस्य आरम्भाः भवन्ति और शठ इति प्रोक्तं शठम् इति प्रोक्तं शठाः भवन्ति ये शठाः अस्य यास्कपठितः शठाः और अस्मिन् भासुरानन्दनाथमते योगिनी हृदये शठाः परशिष्याः भवन्ति ये अन्यमन्त्रेषु दीक्षिताः भवन्ति परशिष्याः शठाः भवन्ति गुरुणा दीक्षाम् अवाप्य अपि ये तत्र न श्रद्धापिताः नन्तकेवं परीक्षितुम् एव दीक्षां प्राप्तवन्तः यद् गुरुणा स्वतः स्वयं ज्ञातुं न वा एवं ये अश्रद्धधानाः भवन्ति ते खलु निरर्थारम्भणं शठम् ईदृगविधं गुरुः शिष्यं न गृह्णीयात् कथञ्चन यदि एवं विधं गुरुः एवं विधं शिष्यं गृह्णीयात् तेन किं भविष्यति यदि गृह्णाति तद्दोषः प्रायो गुरुमपि स्पृशेति यदि एवं यः शिष्यं प्रतिगृह्णीयात् तो तस्य ये दोषाः सन्ति उक्तदोषाः मलिन मलसंक्लिन्नं गुरुः अपि तादृशः एव भविष्यति संसर्गजा दोषगुणाः भवन्ति शिष्यस्य उद्धाराय गुरवः गुरूणां भवन्ति गुणाः और शिष्यः गुरुम् अपि स्वात्मना सह निमज्जयति संसार सागर यदि गृह्णाति तद्दोषः प्रायो गुरुमपि स्पृशे मंत्रिदोषो यथा राज्ञी पत्यो जाया गतोयत् राज्ञः मंत्रीणां दोषेण राजानः लिप्यन्ते यदा तत्र प्रसङ्गः आगतः कस्मिंश्चित् युद्धे कः विजितः इति लिप्सायां राज्ञां म्यूट् क्रियते नीरज भरद्वाज जी म्यूट क्रियते म्यूट ओ नीरज जी म्यूट क्रियते तो गुरुणा दोषेण शिष्यस्य दोषेण गुरवः अपि लिप्यन्ते म्यूट क्रियते ततः कोलाहलं नीरज जी म्यूट कीतां तनिहायाति म्यूट कीता यदि गृह्णीयेत् गृह्णाति तद्दोषः प्रायो गुरुम् अपि स्पृशेत् मन्त्रिदोषो यथा तु गुरुणाः गुरवः तेन कथं गुरूणां तत् सदोषः कथं स्यात् यथा मन्त्रिदोषः राज्ञी मंत्री सेना इत्यादीनां दोषेण राजा लिप्यते यदानीं सेना पराजिता तर्हि सेना पराजिता इति न कोऽपि ब्रूते राजा पराजिता अमुक राजा पराजितः तो सैन्यदोषेण राजा लिप्यते मन्त्रिदोषेण यथा अन्यथा यदि असम्यग्मन्त्रणां कुर्वाणः मन्त्रिणः तेन दोषेण राजानः अपि लिप्यन्ते पत्यो जाया करोति यथा
पत्न्या दोषेण पतिः लिप्यते तथा शिष्यकृतो दोषो गुरुमेदि न संशयः। अतएव गुरुणा शिष्यः विधिवत् परीक्ष्य तर्हि एव 1 2 3 4 वर्षपर्यन्तं शिष्याणां परीक्षणं विधीयते। न संवत्सर उषिताय ब्रूयात् एवं लिखितम्। 1 वर्षपर्यन्तं यः गुरोः सकाशं स्थित्वा येन परिचर्यादिकं न कृतं तस्मै विद्या न प्रदेया। स्नेहाद लोभतो वापि योनुगृह्णाति दीक्षया तस्मिन् गुरौ सशिष्ये तु देवता शाप आपटे। तो यदि गुरु शुश्रूषा लोभेन धन वित्तादि लोभेन और मंत्रम विद्यां वा अयोग्याय शिष्याय उक्त दूषण युताय शिष्याय प्रयच्छेत तो तस्य किं भवति देवता शापमाप्नुयात् देवतानां योगिनीनां भवेत् पशुः। ललिता सहस्रनाम वसु अपि वर्तते। यो ददाति विमूढात्मा तस्मै गुप्यन्ति योगिन्यः सोऽनर्थः सुमहान् स्मृतः। यः विधिवत् शिष्यं परीक्ष्य विद्यां न प्रेच्छति स तु गुरुः स्वयं शिष्येण स तु दुष्यते। गुरुः शिष्यदोषेण लिप्तः स्यात्। एतावता शिष्यलक्षणानि। मधुदिशि महादेवी माता पित्रोर्मही भृति भक्तिर्या सा पदाम्बोजे कार्याणि गुरु सदा। मधुद्विषि मधुरिपु भगवतः भगवती विष्णुवे महादेवे गिरिजाधवे माता पित्रोर्महीवीति माता पिता राजानः तत्कल्पा वा येषां या भक्तिर्भवति सा कार्या निजगुरोः सदा। यथा मातरः पितरः राजानः सत्क्रियन्ते येषां प्रति यदा भक्तिर्भवति तथैव गुरुषु अपि स्यात् इति प्रपञ्चसारः। अकरणीयानि कर्माणि। छायाज्ञापादुकोपानदण्डाश्च शयनासने यानं मनोगतं चान्यद् अन्तेवासी न लङ्घयेत्। गुरूणां छाया गुरूणाम् आज्ञा गुरूणां पादुका अर्थात खणाऊ उपानत गुरूणां यत् पादत्राणं दण्डाश्च गुरोः दण्ड शयनम आसनम यानम ये मोटर इत्यादिकं मनोगतम चान्यद् अन्तेवासी न लङ्घयेत्। यत्किमपि गुरूणां यत् मनोगतम् अभिप्रेतं वस्तुं शिष्यः न लङ्घयेत् अर्थात तान् तेषां लङ्घनं न कुर्यात्। व्याख्यां विवादं स्वातन्त्र्यं कामितां कामजृम्भिकां गुरूणां पुरतः व्याख्या न क्रियते। गुरुणा पुरतः बद्धासनः अपि न उपविश्यते। इदानीं जनाः शिष्टाचारं न जानन्ति। कश्चित् एकः कश्चित् ये स्वामिनां दर्शनार्थम् आगच्छति स्म स गुरूणां पुरतः बद्धपदमासनः तिष्ठति निष्प्रकम्पः। यथा अनेन समाधिलाभः कृतम् गुरूणां पुरतः बद्धपदमासनः। गुरूणां पुरतः व्याख्यानं क्रियते। व्याख्यानं गुरुः शृण्वतु अद्वैतवार्तां न कुर्यात् गुरूणां सह करिचित्। विवादं न कुर्यात् गुरूणां सह विवादः न क्रियते। स्वातन्त्र्यं न भवति। यावद् गुरुकुले स्थितः गुरोः सन्निधौ स्थितः तावद् शिष्येण विवादः स्वातन्त्र्येण न स्थेयं। गुरोः पारतन्त्र्यं गुरोः अनुकूलतया मठिकादौ स्थेयं। संसारिकविलासा गुरूणां पुरतः कामवासना निद्रा कुतर्क क्रोध इत्यादीनां गुरुगृहे तिष्ठन् परित्यागः क्रियते। सग्राम्यधर्म विनमूत्रोत्सर्गनिष्ठीवनादिकम्। गुरुकुले निवसन् ग्राम्य धर्म और गुरुकुल परिसरे ये दीर्घशंका लघुशंका इत्यादि न क्रियन्ते। तत्र निष्ठीवनम् और छर्दि इत्यादिकं गुरोः सन्निधौ न कुर्यात्। तत्र चतुः हस्तपरिमितं क्षेत्रं गुरूणां गुरुपादुकायाः परितः तद्भवति गुरूणां क्षेत्रं यद्वा नारायण क्षेत्रम्। अस्मिन् अवधानपूर्वकम् अत्र किमपि अपवित्रं न स्यात्। ग्राहो किमनृतं निद्रां रणं चित्रयविक्रणम्
गुरूणां पुरतः ग्राह उक्तिः तत्र ग्राह उक्ति कश्चित् आग्रहविशेषः न करणीयम् अनृतं मिथ्याभाषणं न कुर्यात् गुरूणां पुरतः शयनं न क्रियात् ऋणं न ददीत् क्रयविक्रयवार्ता न क्रियते सपत्नैश्च समागमम् गुरूणां शत्रूणां सह संधिः न क्रियते ये गुरुं द्रुह्यन्ति गुरुः यैः गुरवः अनाद्रियन्ते तेषां सह संसर्गः न क्रियते इष्टं वा निष्टमादिष्टं गुरुणा यत्तु गुरुवपि त्वरया परया कुर्यात् बुद्ध्या सम्यक् जिह्मया गुरुणा यत्किमपि अनिष्टं यदधिकं न्यूनं त्वरया यत्किमपि गुरुणा आदिष्टं तत्शिष्येन झटिति यथाशीघ्रं पूरणीयं कर्मणा मनसा वाचा भक्तियुजा गुरुं निर्व्याजं पूजयेत् शिष्यो निजकार्यप्रसिद्धये भक्तियुक्तः सन् मनसा वाचा कर्मणा गुरोः शुश्रूषणं कुर्यात् निर्व्याजं पूजयेत् शिष्यः कयापि कामनया प्रेरितः न हि निष्कामभावेन शिष्यः गुरोः पूजनं कुर्यात् निजकार्यप्रसिद्धये गुरोः यत्किमपि मनसि कामना स्यात् तस्य पूर्त्यर्थं गुरोः पूजनं कुर्यात् लोकोद्वेगकरी या च मर्मनिकृन्दिनी स्थित्युच्छेदकरी या च ताङ्गिरं नैव भाषेत् गुरूणां पुरतः येन वचनेन लोकेषु उद्वेगः भवति लोकाः उद्विग्नाः जायन्ते या च मर्म निकृन्तति ये मर्म हृदयं ये वेदनाम् उत्पादयितुं यत् वचोभिः यत् अन्येषाम् अनिष्टचिन्तनं यत् क्रियते तद्गुरूणां पुरतः कदानीमपि न कुर्यात् स्थित्युच्छेदकरी या च ताङ्गिरं नैव भाषयेत् यया गिरया स्थितिकृत्यस्य उच्छेदः भवति तादृशी वाणी अपि गुरूणां सन्निधौ न उच्चारयेत् लोकविद्वेषकवेषत्यागः लोकाः येन वेषेण उद्विज्यन्ते तादृशं वेषं न धारयेत् रम्यमप्युज्जलमभिमनसो समीहितं लोकविद्वेषणं देशं न गृह्णीयात् कदाचन शिष्याचार्यस्य अर्थात् मनसो विसमीहितं लोकाः येन उद्विज्यन्ते तादृशं वेषं गुरूणां पुरतः न धारयेत् सदाचारी शिष्यः किम् इत्याचारयुतः सम्यक् आचार्यं यः समर्थयेत् कृतकृत्यः स वै शिष्यः परत्रेह च नन्दति एवं स कृतकृत्यः सन् शिष्य दूषणान् विहाय और शिष्याणां गुणान् आसाद्य यह गुरूपसदनं गुरोः सेवां करोति स शिष्यः अस्मिन् लोके परलोके च धन्यः भवति देवान् ऋषीनपि पितॄन् अतिथींश्च तथाग्नीन् नित्योद्यतेन मनसा दिनशो अर्चयेत् यः इष्टवान् इष्टानवाप्य सकलानिह भोगजातान् प्रीत्य प्रयाति परमाधिपं सः देवतानां ऋषीणां पितॄणां तिथीनाम् अग्नीनां नित्योद्यतेन मनसा यह प्रतिदिनं एतेषाम् अर्चनं करोति स इष्टभोगान् अवाप्य सकल भोगजातान् अधिगत्य प्रेत्य अस्मात् लोकात् प्रेत्य परमं पदमादिपुंसः परमेश्वरस्य परमं पदं प्राप्नोति अग्रे पठ्यतां जी इत्थं मूलप्रकृत्यक्षरविकृति इत्थं मूलप्रकृत्यक्षरविकृति लिपिभ्रात जात ग्रह रक्षा क्षेत्राद्याबद्धभूतेन्द्रियगुणरविन् रविचन्द्राग्निसम्प्रोतरूपै मन्त्रस्तद्देवताभिर्मुनिभिरपि ध्यान होमार्चनाभिस्तन्त्रेऽस्मिन् पञ्चभेदैरपि कमलजते दर्शितोऽयं प्रपञ्चः निराश्रया विप्रकृतिस्वभावतो विभिन्नकारादि समुत्थितौजसा जगन्ति पुष्णान्ति रवीन्दुवल्लयो नमोऽस्तु तस्मै परिपूर्णतेजसे नमः नमोऽस्तु तस्मै परिपूर्णते इदानीं ग्रन्थारम्भः स्मर्यते भवता
त्रिदेवाः ब्रह्मा विष्णुमहेश्वराः क्षीरसागरस्य तटे गताः। क्षीरसागरः किं शुद्धम् अन्तःकरणम्। तत्र भगवन्तं शेषशायिनं नारायणं भगवन्तम् अवाप्य तं सम्प्रार्थ्य तस्य सकाशात् मन्त्रादिविद्या पुरुषविद्या परमपुरुषविद्या इत्यादि सर्वेषाम् एव मन्त्राणां भगवतः नारायणस्य पुरतः अर्थात् शेषशायी शायिनः नारायणस्य पुरतः सम्पूर्णं मन्त्रादिवृत्तान्तम् अधिगतम्। तो अतएव स एव परमविष्णुः सम्पूर्णं प्रपञ्चसार तन्त्रम् उपदिश्य कथयति निगदितं सकलमप्यर्थमनूद्य उपसंहरति इत्थमिति मूलप्रकृतिश्चासो अक्षरं चेति मूलप्रकृत्यक्षरं भुवनेश्वरी बीजम्। लिपिभ्रातं मातृका क्षेत्राणि राशयः 12 राशयः आदिपदेन तिथिकरणग्रहाः गुणाः सप्पादयः क्षेत्राद्यैर आबद्धा ये भूतेन्द्रियादयः तैः सम्प्रोक्तं रूपं येषां मन्त्रादीनां तैः सह जगत्प्रपञ्चो विस्तारो विज्ञानप्रपञ्चो वा तन्त्रे दर्शिता इति योजना कमलज इति संवृत्ता। कमलजः ब्रह्माणं भगवान् श्रीहरिः सम्बोधयति। यदाश्रया विप्रकृतिस्वभावतो विभिन्नतारादिसमुत्थितौ सह जगन्ति पुष्णन्ति रवीन्दुवन्नयो तस्मै नमोस्तु तस्मै परिपूर्यात्मने वसे। तद्देतावता विरमिष्यामः। श्वः अस्य वशिष्ठो भागः प्रपञ्चनायस्य नित्याषोडशिकारणवः श्वः अधीयते स्मृताति। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्म परमार्थाय। नारायण। प्रणम्यन्ते स्वामी चरण। प्रणम्यन्ते स्वामी चरण। प्रणाम स्वामी जी।